नारायण अखिलगुरो भगवन्नमस्ते। नमस्ते। दशकं 9 ब्रह्मणस्तपः भुवननिर्मितश्च स्थितः स कमलोद्भव स्थितः स कमलोद्भव तव हि नाभिपङ्केरुहे तव हि नाभिपङ्केरुहे स्थितः स कमलोद्भव स्थितः स कमलोद्भव तव हि नाभिपङ्केरुहे तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा कुतः स्विदितमम्बुधा उदितमित्यनालोकयन् उदितमित्यनालोकयन् कुतस्विदितमम्बुधा कुतः स्विदितमम्बुधा उदितमित्यनालोकयन् उदितमित्यनालोकयन् तदीक्षणकुतूहलात् तदीक्षिणकुतूहलात् प्रतिदिशं विवृत्ताननम् प्रतिदिशं विवृताननम् तदीक्षणकुतूहलात् तदीक्षिणकुतूहलात् प्रतिदिशं विवृत्ताननम् प्रतिदिशं विवृत्ताननम् चतुर्वदनतामगात् चतुर्वदनतामगात् विकसदष्टदृष्ट्यं भुजा विकसदष्टदृष्ट्यम्बुजाम् चतुर्वदनतामगात् चतुर्वदनतामगात् विकसदष्टदृष्ट्यं भुजा विकसदष्टदृष्टम्बुजाम् स्थितः स कमलोद्भव तव हि नाभिपङ्केरुहे स्थितः स कमलोद्भव तव हि नाभिपङ्केरुहे कुतः स्विदिदमम्बुधा उदितमित्यनालोकयन् कुतस्विदितमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननम् तदीक्षिणकुतूहलात् प्रतिदिशं विवृत्ताननम् चतुर्वदनतामगाद्विकसदष्टदृष्ट्यं भुजा चतुर्वदनतामगात् विकसदष्टदृष्ट्याम्बुजाम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतः स्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननम् चतुर्वदनतामगाद्विकसदष्टदृष्ट्यं भुजा महार्णवविघूर्णितम् महार्णवविगूर्णितम् कमलमेव तत्केवलम् कमलमेव तत्केवलम् महार्णवविघूर्णितम् महार्णवविगूर्णितम् कमलमेव तत्केवलम् कमलमेव तत्केवलम् विलोक्य तदुपाश्रयम् विलोक्य तदुपाश्रयम् तव तनुं तु नालोकयन् तव तनुं तु नालोकयन् विलोक्य तदुपाश्रयम् विलोक्य तदुपाश्रयम् तव तनुं तु नालोकयन् तव तनुं तु नालोकयन् कयेष कमलोदरे
स एष कमलोदरे महति निस्सहायो ह्यहम् महति निस्सहायोऽस्यहम् क एष कमलोदरे स एष कमलोदरे महति निस्सहायो ह्यहम् महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजम् उत स्विदितमम्बुजम् समजनीति चिन्तामगात् समजनीति चिन्तामगात् कुतस्विदिदमम्बुजम् उत स्विदितमम्बुजम् समजनीति चिन्तामगात् समजनीति चिन्तामगात् महार्णवविघूर्णितं कमलमेव तत्केवलम् महार्णवविकूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयम् तव तनुं तु नालोकयन् लोक्य तदुपाश्रयम् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् स एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजम् समजनीति चिन्तामगात् तस्विदितमम्बुजम् समजनीति चिन्तामगात् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयम् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजम् समजनीति चिन्तामगात् अमुष्य हि सरोरुह अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् किमपि कारणं सम्भवेत् अमुष्य हि सरोरुह अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः इति स्म कृतनिश्चयः स खलु नालरन्ध्राद्वना न खलु नाळरन्ध्रात्मना इति स्म कृतनिश्चयः इति स्म कृतनिश्चयः स खलु नालरन्ध्राद्वना न खलु नाळरन्ध्रात्मना स योगबलविद्यया प्रयोगबलविद्यया समवरूढवान् प्रौढधीः समयरूढवान् प्रौढतीः स योगबलविद्यया प्रयोगबलविद्यया समवरूढवान् प्रौढधीः समयरूढवान् प्रौढधीः त्वदीयमतिमोहनम् त्वदीयमतिमोहनम् न तु कळेबरं दृष्टवान् न तु कळेबरं दृष्टवान् त्वदीयमतिमोहनम् त्वदीयमतिमोहनम् न तु कळेबरं दृष्टवान्
न तु कळेबरं दृष्टवान् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् अमोक्ष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नाळरन्ध्राद्वना इति स्म कृतनिश्चय स खलु नाळरन्ध्रात्मना स योगबलविद्यया समवरूढवान् प्रौढधीः स्वयोगबलविद्यया समयरूढवान् प्रौढतीः त्वदीयमतिमोहनं न तु कळेबरं दृष्टवान् त्वदीयमदिमोहनं न तु कळेबरं दृष्टवान् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राद्वना स योगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनम् न तु कळेबरं दृष्टवान् ततः सकलनालिका ततः सकलनालिका विवरमार्गगो मार्गयन् विवरमार्गको मार्गयन् ततः सकलनालिका ततः सकलनालिका विवरमार्गगो मार्गयन् विवरमार्गको मार्गयन् प्रयस्य शतवत्सरम् प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् किमपि नैव सन्दृष्टवान् प्रयस्य शतवत्सरम् प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे धृवत्य कमलोदरे सुखनिषण्ण एकाग्रधीः सुखनिषण्ण एकाग्रधीः निवृत्य कमलोदरे निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः सुखनिषण्ण एकाग्रधीः समाधिबलमादधे समाधिफलमादते भवदनुग्रहैकाग्रही भवदनुग्रहैकाग्रही समाधिबलमादधे समाधिफलमादते भवदनुग्रहैकाग्रही भवदनुग्रहैकाग्रही ततः सकलनालिका विवरमार्गगो मार्गयन् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः
समाधिबलमादधे भवदनुग्रहैकाग्रही समाधिफलमादते भवदनुग्रहैकाग्रही ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहै काग्रही शतेन परिवत्सरैर् शतेन परिवत्सरैर् दृढसमाधिबन्धोल्लसत् दृढसमाधिबन्धोल्लसत् शतेन परिवत्सरैर् शतेन परिवत्सरैर् दृढसमाधिबन्धोल्लसत् दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः स खलु पद्मिनी सम्भवः प्रबोधविशदीकृतः प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतम् अदृष्टचरमद्भुतम् तव हि रूपमन्तर्दृशा तव हि रूपमन्तर्दृशा अदृष्टचरमद्भुतम् अदृष्टचरमद्भुतम् तव हि रूपमन्तर्दृशा तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीः व्यचष्टपरितुष्टतीः भुजगभोगभागाश्रयम् भुजगभोगभागाश्रयम् व्यचष्टपरितुष्टधीः व्यचष्टपरितुष्टतीः भुजगभोगभागाश्रयम् भुजगभोगभागाश्रयम् शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः प्रबोधविशदीकृत स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा अदृष्टचरमद्भुतम् तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमुकुटोल्लसत् किरीटमुकुटोल्लसत् कटकहारकेयूरयुम् कटकहारकेयूरयु किरीटमुकुटोल्लसत् किरीटमुकुटोल्लसत् कटकहारकेयूरयुम्
कटकहारकेयूरयुम् मणिस्फुरतमेखलम् मणिस्फुरतमेकलम् सुपरिवीतपीताम्बरम् सुपरिवीतपीताम्बरम् मणिस्फुरतमेखलम् मणिस्फुरतमेकलम् सुपरिवीतपीताम्बरम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभम् फलाय कुसुमप्रभम् गलतलोलसत्कौस्तुभम् हलतलोल्लसत्कौस्तुभम् कलाय कुसुमप्रभम् फलाय कुसुमप्रभम् गलतलोलसत्कौस्तुभम् हलतलोल्लसत्कौस्तुभम् वपोस्तदयि वपुस्तदैभावये कमलजन्मने दर्शितम् कमलजन्मने दर्शितम् वपोस्तदयि वपुस्तदैभावये कमलजन्मने दर्शितम् कमलजन्मने दर्शितम् किरीटमुकुटोल्लसत्कटकहारकेयूरयुम् इति किरीटमुकुटोल्लसत् कटकहारकेयूरयुम् मणिस्फुरतमेखलम् सुपरिवीतपीताम्बरम् स्फुरतमेकलम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभम् गलतलोलसत्कौस्तुभम् फलाय कुसुमप्रभम् कलतलोल्लसत्कौस्तुभम् वपोस्तदयि कमलजन्मने दर्शितम् वपुस्तैव वपुस्तदैभावये कमलजन्मने दर्शितम् किरीटमुकुटोल्लसत्कटकहारकेयूरयुम् मणिस्फुरतमेकलम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभम् गलतलोलसत्कौस्तुभम् वपोस्तदयि कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते प्रचुरवैभव श्रीपते श्रुतिप्रकरदर्शित श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते प्रचुरवैभव श्रीपते हरे जय जय प्रभो हरे जय जय प्रभो पदमुशैषिदिष्ट्या दृशोः पादमुपैषि दृष्ट्या दृशो हरे जय जय प्रभो हरे जय जय प्रभो पदमुपैषिदिष्ट्या दृशोः पादमुपैषि दृष्ट्या दृशोः कुरुष्व धियमाशु मे कुरुष्व धियमासु मे भुवननिर्मितौ कर्मठाम् भुवननिर्मितौ कर्मटाम् कुरुष्व धियमाशु मे कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् भुवननिर्मितौ कर्मटाम् इति द्रुहिणवर्णितः इति दृहिणवर्णितः स्वगुणबंहिमा पाहि माम् स्वगुणबंहि मा पाहि माम्
इति द्रुहिणवर्णित इति द्रुहिणवर्णित स्वगुणबंहिमा पाहि माम्। स्वगुणबंहिमा पाहि माम्। श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः। हरे जय जय प्रभो पदमुपैषि दृष्ट्यादृशो कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम्। पुरुष्वधियमासु मे भुवननिर्मितौ कर्मटाम्। इति द्रुहिणवर्णितः स्वगुणबंहिमा पाहि माम्। इति द्रुहिणवर्णितः स्वगुणबंहिमा पाहि माम्। श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः। कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम्। इति द्रुहिणवर्णित स्वगुणबंहिमा पाहि माम्। लभस्व भुवनत्रय लभस्व भुवनत्रय रचनदक्षतामक्षताम्। रचनदक्षतामक्षताम्। लभस्व भुवनत्रय लभस्व भुवनत्रय रचनदक्षतामक्षताम्। रचनदक्षतामक्षताम्। गृहाणमदनुग्रहम् गृहाणमदनुग्रहम् कुरु तपश्च भूयो विधे। गुरुतपश्च भूयो विदे गृहाणमदनुग्रहम् मदनुग्रहम् कुरु तपश्च भूयो विधे। गुरुतपश्च भूयो विदे भवत्वखिल साधनी भवद्वकिल साधनी मयि च भक्तिरत्युत्कटेत्। मयि च भक्तिरत्युत्कटेत् भवत्वखिल साधनी भवद्वकिल साधनी मयि च भक्तिरत्युत्कटेत्। मयि च भक्तिरत्युत्कटेत् उदीर्य गिरमादधा युयुयीर्य गिरमादता मुदितचेतसं वेधसम्। उदितचेतसं वेदसम् उदीर्य गिरमादधा युदीर्य गिरमादता मुदितचेतसं वेधसम्। उदितचेतसं वेदसम् लभस्व भुवनत्रय रचनदक्षतामक्षताम्। लभस्व भुवनत्रय रचनदक्षतामक्षताम्। गृहाणमदनुग्रहम् कुरु तपश्च भूयो विधे। गृहाणमदनुग्रहम् गुरुतपश्च भूयो विदे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्। भवद्वकिल साधनी मयि च भक्तिरत्युत्कटेत् उदीर्य गिरमादधा मुदितचेतसं वेधसम्। युदीर्य किरमादता मुदितचेतसं वेदसम्
लभस्व भुवनत्रय रचनदक्षतामक्षतां गृहाणमदनुग्रहम् कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरत्युत्कठेत् उदीर्य गिरमादधा मुदितचेतसं वेधसं शतं कृततपास्ततः कृततपास्ततः स खलु दिव्यसंवत्सरान् सकलु दिव्यसंवत्सरान् शतं कृततपास्ततः कृततपास्ततः स खलु दिव्यसंवत्सरान् सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलम् अवा अवाप्य च तपोबलम् मतिबलं च पूर्वाधिकम् मतिबलं च पूर्वाधिकम् अवाप्य च तपोबलम् अवाप्य च तपोबलम् मतिबलं च पूर्वाधिकम् मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितम् उदीक्ष्य किल कम्पितम् पयसि पङ्कजं वायुना पयसि पङ्कजं वायुना उदीक्ष्य किल कम्पितम् उदीक्ष्य किल कम्पितम् पयसि पङ्कजं वायुना पयसि पङ्कजं वायुना भवद्बलविजृम्भितः भवद्बलवृजुम्बितः पवनपाथसी पीतवान् पवनपादसी पीतवान् भवद्बलविजृम्भितः भवत्फलवृजुम्बितः पवनपाथसी पीतवान् पवनपादसी पीतवान् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् शतं कृततपास्ततः सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् अवाप्य च तपोबलं मदिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् भवत्फलवृजुम्बितः पवनपादसी पीतवान् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः तवैव कृपया पुनः सरसिजेन तेनैव सह सरसिजेन तेनैव सह तवैव कृपया पुनः तवैव कृपया पुनः सरसिजेन तेनैव सह सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीम् प्रकल्प्य भुवनत्रयीम्
प्रववृते प्रजानिर्मितौ प्रववृते प्रजा निर्मितौ प्रकल्प्य भुवनत्रयीम् प्रकल्प्य भुवनत्रयीम् प्रववृते प्रजानिर्मितौ प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो तथामित कृपावरो गुरुमरुत्पुराधीश्वर गुरुमरुत्पुराधीश्वर तथाविध कृपाभरो तथावित कृपावरो गुरुमरुत्पुराधीश्वर गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि माम् त्वमाशु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः गुरुदयोक्षितैः ईक्षितैः त्वमाशु परिपाहि माम् त्वमाशु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः गुरुदयोक्षितैरीक्षितैः तवैव कृपया पुनः सरसिजेन तेनैव सह तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर तथाविध कृपापरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः त्वमाहु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पाचरणं नारायण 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 ॐ